हर हर ॐ यत्कथिते सम्पर्कात् परमानुसम्भवः तस्मै ते चरणाब्जाय पाद्यं शुद्धाय कल्पये। श्रीगुरो वीरभद्रेश्वर स्वामिने नमः। पादयोः पाद्यं समर्पयामि। मूलेन शुद्धोदकेन स्नापयामि। ॐ तापत्रयहरं दिव्यं परमात्मलक्ष्मणं तापत्रयवेदमुक्ते तवार्घ्यं कल्पयाम्यहम्। श्रीगुरो वीरभद्रेश्वर स्वामिने नमः। हस्तयोः अर्घ्यमर्घ्यं स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। वेदानां वेदाय देवानां देवतात्मने आचमनं कल्पयामि। शुद्धानां शुद्ध्येतवे। श्रीगुरो वीरभद्रेश्वर स्वामिने नमः। मुखाम्बुजे आचमनं समर्पयामि। मोदेन शुद्धोदकेन स्नापयामि। ॐ सर्वकालिश्चयीनाय परिपूर्णसुखात्मने मधुपर्कं महादेव कल्पयामि। प्रसीद मे। श्रीगुरो वीरभद्रेश्वर स्वामिने नमः। मधुपर्कां स्नापयामि। ॐ मूलेन शुद्धोदकेन स्नापयामि। आप्याय स्वमेदुते विश्वनासोमरश्मियं भवाभाज्यस्य रङ्गते। श्रीगुरो वीरभद्रेश्वर स्वामिने नमः। क्षीरं समर्पयामि। मूलेन शुद्धोदकेन स्नापयामि। ॐ श्रीगुरुभ्यो नमः। दधिक्रावण्णापारिशं देष्णारस्य वाजिनः सुरभिर्वामकर्पणाञ्चेतारिषितां। श्रीगुरो वीरभद्रेश्वर स्वामिने नमः। दध्नां स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। शुक्रवचे ज्योतिर्मे तेजसि देवो उत्तमितो गुणच्छिद्रेण पवित्रेण वसोऽसुरिष्टरश्मिः। घृतां स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। हर ॐ श्रीगुरुभ्यो नमः। हर ॐ मदो वातारुदायिते मनुष्यन्ति हिन्दवः माद्वेन सन्तोषिणे मददत्तमुदोषतो मधुमत्पार्थिवं मृजः मदो देवरस्तु नक्तिदः मधुमानो वनस्पतिर्मधुमामस्तु सूर्यः माद्भिर्गावो भवन्तु नः। श्रीगुरो वीरभद्रेश्वर स्वामिने नमः। मधुना स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। ॐ साधुपवस्तदिव्याय जन्मने स्वादुरिन्द्राय सुहृतनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमामदाभ्यः शर्करे स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। ॐ प्रगाव्यमुशने गोब्वाणो देवो देवानां जनिवाह विभक्ते महीरतशिवन्दः पावकपदावराहोऽभ्येतिरेपन्ना। श्रीगुरो वीरभद्रेश्वर स्वामिने नमः। कदलीपदार्थेन स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। ॐ आपो वा इदमासं सर्वमेव स प्रजापतिरेकपुष्करवर्णिसमभवत तस्यान्तरमनसे कामसमवर्तता इदगुं सृजेयं यते। श्रीगुरो वीरभद्रेश्वर स्वामिने नमः। नारीकेलसेन स्नापयामि। मूलेन शुद्धोदकेन स्नापयामि। ॐ परमानन्दभोगाब्धो निमग्नो निजमूर्तये साङ्गोपाङ्गमिदं स्नानं कल्पयामि। प्रसीद मे। शुद्धजलेन स्नापयामि। ॐ अनादिशाश्वतं शान्तं चैतन्यं चित्स्वरूपकं चिरं वृषभाकारं चिद्भस्मलिङ्गदारणं दिव्यभस्मां धारयामि। परमानन्दसौरभ्यं परिपूर्णदिगान्तरं गृहाणां परमं गन्धं कृपाया परमेश्वरः परमगन्धं धारयामि। अक्षतां धवलां दिव्यस्तदण्डलां मिश्रयामि अर्पयामि महाभक्तपरमेश्वरम्। अलङ्कारार्थक्षतां समर्पयामि। त्रिदलं त्रिगुणाकारं त्रिनेचं तत्त्रियायुधं त्रिजन्म पापसंहारं एकबिल्वां शिवार्पणम्। सदा वसन्तं हृदयारविन्दम् ॐ वामे सहितं नमामि। कर्पूरदीपां दर्शयामि नैवेद्यां षट्रसोपेतं नानाभक्ष्यमन्वितं दधिक्षीणामृतोपेतो नैवेद्यां निवेदयामि नैवेद्यानन्तरे आचमनं समर्पयामि भोगे फलसमायुक्तं नागवल्लेदलेप्तं कर्पूरचूर्णं संयुक्तं ताम्बूलं प्रीयताम् हिरण्यगर्भगर्भस्थं मेम बीजायुवावसो अनन्तपुण्यफलदत्ता प्रेच्छामि मेश्वरः दक्षिणां समर्पयामि प्रकृष्टपापनाशाय प्रकृष्टफलसिद्धये प्रदक्षिणा करोमीशा प्रसीद नमस्कारं करोमि मूलेन शुद्धोदकेन स्नापयामि। ॐ श्री गुरुभ्यो नमः। हरः अस्य श्रीरुद्रस्य कृष्णस्यानुष्टुप्छन्दः अघोरर्षे सङ्कर्षणमूर्ते स्वरूपो योऽसावादित्यः परमपुरुषस्य एषो रुद्रो देवता अग्ने गुप्तरमायामिष्टिकायागुं शतरुद्रीय जपाभिषेकयोर्विनियोगः।